शुक्लाम् बरधरम् विष्णुम् शशिवर्णं, चतुर्भुजम् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदन्तो वक्रतुण्डो गजवक्रो महोदरः लम्बोदरो धूम्रवर्णो विकटो विघ्ननाशः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः भीम प्रमोद अमोद सुरानन्दो मदोत्कटः हे रम्बशम्बरशम्भुः लम्बकर्णो महाबलः नन्दनो लम्पटो भीमो मेघनादो गणञ्जयः विनायको विरूपाक्षो वीरशूरवरप्रदः महागणपतिर्बुद्धिप्रियः क्षिप्रसादकः रुद्रप्रियो गणाध्यक्ष कुमारगुरुरीशानपुत्रो मूषकवाहनः सिद्धिप्रियसिद्धिपतिः सिद्धिसिद्धिविनायकः सिद्धि अविघ्नस्तुम्बुरः सिंहवाहनो मोहिनीप्रिय कटङ्गको राजपुत्र शाकलः सम्मितो मितः कूष्माण्डसामसम्भूति दुर्जयो धूर्जयो जयाः च भूतानां पतिरव्ययः विश्वकर्ता विश्वमुखो विश्वरूपो निधिर्गुणः कविः कवीना वृषभो ब्रह्मण्यो ब्रह्मविप्रियः ज्येष्ठराजो निधिपतिर्निधिप्रिय प्रतिप्रियः हिरण्मयपुरान्तस्थः सूर्यमण्डलमध्यगः कराहतिध्वस्तसिन्धुसलिलः पूषदन्तभित् उमाङ्ककेलीकुतुकी कुतुकी मुक्तिदः कुलपावनः किरीटी कुण्डलीहारी वनमा